श्री गोकुलाष्टकम् श्रीमद्गोकुलसर्वस्वम् श्रीमद्गोकुलमण्डनम् श्रीमद्गोकुलधृक्तारा श्रीमद्गोकुलजीवनम् श्रीमद्गोकुलमात्रेशः श्रीमद्गोकुलपालकः श्रीमद्गोकुललीलाब्धिः श्रीमद्गोकुलसंश्रयः श्रीमद्गोकुलजीवात्मा श्रीमद्गोकुलमानसः श्रीमद्गोकुलदुःखघ्नः श्रीमद्गोकुलवीक्षितः श्रीमद्गोकुलसौन्दर्यम् श्रीमद्गोकुलसत्फलम् श्रीमद्गोकुलगोप्राणः श्रीमद्गोकुलकामदः श्रीमद्गोकुलराकेशः श्रीमद्गोकुलतारकः श्रीमद्गोकुलपद्माळिः श्रीमद्गोकुलसंस्तुतः श्रीमद्गोकुलसङ्गीतः श्रीमद्गोकुललास्यकृत् श्रीमद्गोकुलभावात्मा श्रीमद्गोकुलपोषकः श्रीमद्गोकुलहृत्स्थानः श्रीमद्गोकुलसंवृतः श्रीमद्गोकुलदृक्पुष्पः श्रीमद्गोकुलमोदितः श्रीमद्गोकुलगोपीशः श्रीमद्गोकुललालितः श्रीमद्गोकुलभोग्यश्रीः श्रीः श्रीगोकुलेशनामानि वदने मम वसन्तु सन्ततं चैव च हृदये सदा इति श्रीविठ्ठलेश्वरविरचित श्रीगोकुलाष्टकम् श्रीगोकुलेशाष्टकम् नन्दगोपभूपवंशभूषणं विदूषणम् भूमिभूतिभूरिभाग्यभाजनम्भयापहम् धेनुधर्मरक्षणावतीर्णपूर्णविग्रहं नीलवारिवाहकान्ति गोकुलेशमाश्रयेम् गोपबालसुन्दरी गणावृतं कलानिधिं रासमण्डली पद्मयोनिशङ्करादिदेवबृन्दवन्दितं नीलवारिवाहकान्तिगोकुलेशमाश्रये गोपराजरत् राजिमन्दिरानुरिङ्गणं गोपबालबालिकाकलानुरुद्धगायनम् सुन्दरीमनोजभावभाजनाम्बुजाननं नीलवारिवाहकान्तिगोकुलेशमाश्रये कंसकेशिकुञ्जराजदुष्टदैत्युताचलम् कामधेनुकारिताभिधानशोभितं नीलवारिवाहकांति। गोकुलेशमाश्रये गोपिकागृहान्तगुप्त गव्यचौर्य चञ्चलम् दुग्धबाण्डभेदभीतलज्जितास्य पङ्कजम् धेनुधूलिधूसराङ्गशोभिहार नूपुरम् नीलवारिवाहकान्ति गोकुलेशमाश्रये वत्सधेनुगोपबालभीषणास्य वह्निपम् केकिपिञ्च कल्पितावतं सशोभिताननम् वेणुवादमत्तघोषसुन्दरीमनोहरं नीलवारिवाहकान्ति गोकुलेशमाश्रये गर्वितामरेन्द्रकल्पकल्पितान्नभोजनं शारदारविन्दबृन्दशोभिहं दिव्यगन्धलुग्धभृङ्गपारिजातमालिनम् नीलवारिवाहकान्ति गोकुलेशमाश्रये वासरावसानगोष्ठगामि गोगणानुगम् धेनुदोहदेहगेहमोह विस्मयक्रियम् गो नीलवारिवाहकान्ति गोकुलेशमाश्रये इति श्रीरघुनाथाचार्यविरचित श्रीगोकुलेशाष्टकम्